शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च कट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः शर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्दकासूरसूदनः गङ्गाधरो ललाटाक्षः कालकालकृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियस्वरमयस्त्रगीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणानाथः प्रजापतिः हिरण्यरेता दुर्दर्शो गिरीशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासः पुरारातिर्भगवान् प्रमतादिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणुरहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवो व्ययो हरिः पूषदन्तविदव्यग्रो दक्षाध्वरहरो हरः भगनेत्राविदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गः प्रदोदन्तस्तारकः परमेश्वरः।